अस्मच्छ्री गुरुचरणारविन्दाभ्यो नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमः। नमः सर्वेभ्यः। प्रामाण्यवादे स्वतोग्राह्यं विषये किञ्चित् पश्यामः। तत्र प्रामाण्यवादे पङ्क्तिः अस्ति। अतः ज्ञानानां तद्वत् प्रकारकत्वं स्वतोग्राह्यं वा परतो वा इति विचार्यते। अत्र ज्ञानानाम् इत्युक्ते परमात्मज्ञानानामेव प्रामाण्यमेव खलु इदानीं गृह्यते। अतः षष्ट्याः वृत्तित्वं ज्ञाननिष्ठं भवति। ज्ञानवृत्तित्वविशिष्टं तद्वति इत्युक्ते तद्विशेष्यकनिरूपित तत्प्रकारत्वरूपं प्रामाण्यं स्वतः ग्राह्यं अन्यथा परतः ग्राह्यं। स्वतः ग्राह्यम् इत्युक्ते ये ये पदार्थाः ज्ञाने ये ये विषयाः वर्तन्ते तयैव गृहीतेव प्रामाण्यमपि तासाम् अतिरिक्तमपि किञ्चित् आवश्यकं परतः गृह्यते। मीमांसकानां मते प्रामाण्यं सुतो ग्राह्यम् इति, नैयायिकानां मते परतः ग्राह्यम् इति। कथमिति पश्यामः। मीमांसकानां मतेपि मतत्रयं वर्तते। गुरुमतमिति प्राभाकरणमतमेकमस्ति, मिश्रमतमिति मुरारिमिश्राणामतमस्ति, भाट्टमतमस्ति, कुमारिलभट्टमतमपि अस्ति। गुरुमते किं वदन्ति, सर्वस्मिन् ज्ञाने प्रियं भासते इति ज्ञानं माता ज्ञानस्य आश्रयः, ज्ञानस्य आश्रयः आत्मा इति, ज्ञानस्य आश्रयः ज्ञात्मा इति, ज्ञेयः इत्युक्ते विषयः। सर्वस्मिन् ज्ञाने एव भासते। ज्ञाने प्रामाण्यं स्वतः इत्युक्ते स्वस्मात् व्यवसायज्ञानात् यः व्यवसायज्ञानं वर्तते तत् ज्ञानादेव ग्राह्यम् इति तेषां मतं। पश्यामः, अयं घटः इति वर्तते चेत् घटविषयकज्ञानवान् अहम् इति व्यवसायज्ञानम् उत्पद्यते एव खलु। व्यवसायस्य स्वप्रकाशात्मकता वर्तते। यदा दीपज्वालादर्शनार्थम् अन्यदीपस्य आवश्यकता नास्ति, ज्ञानस्य दर्शनार्थम् अन्यत्र आवश्यकता नास्ति, स्वयमेव प्रकाश्यते तत्र। तत्र घटविषयकज्ञानवानहम् इति व्यवसायज्ञानं प्रथमोत्पद्यते। व्यवसायस्य स्वप्रकाशात्मकता वर्तते, अतः स्वेनैव प्रामाण्यं गृह्यते तत्र इति गुरुवर्णं वदति। अन्यस्य कस्यापि तस्य आवश्यकता नास्ति इति प्राभाकरणं वदति। मिश्रमतं किम् उच्यते? मिश्रमते किम् उच्यते इति चेत् ज्ञाने प्रामाण्यं स्वस्मात्, स्वतः इत्युक्ते स्वतः इत्युक्ते अत्र स्वस्मात् स्वं भवति प्रामाण्यमेव। स्वतः इत्युक्ते स्वस्मात् ज्ञाने प्रामाण्यं स्वस्मादेव खलु अनुव्यवसायज्ञानात् ग्राह्यं भवति। अयं घटः इति व्यवसायज्ञानानन्तरं घटत्वेन घटम् अहं जानामि इति अनुव्यवसायात्मकं लौकिकमानसं ज्ञानविषयज्ञानम् उत्पद्यते। तेन अनुव्यवसायेन व्यवसायज्ञानगतं प्रामाण्यमपि गृह्यते। अनुव्यवसायमतं भवति मिश्रणं मतं, व्यवसायमतं भवति गुरुवर्णं मतं। भाट्टमते किमुच्यते इत्युक्ते ज्ञाने प्रामाण्यं स्वस्मात् ज्ञाततालिङ्गक अन्मित्या एव ग्राह्यम् इति तेषां मते ज्ञानं सर्वमपि अतीन्द्रियं भवति, अभवत्वम् अदृष्टं। घटस्य प्राथमिकं व्यवसायात्मकज्ञानं, तस्य ग्राहिका अनुमितिः, तया अनुमित्या प्रामाण्यं विद्यते इति तेषां मतं। घटः घटत्वविशेषकघटत्वप्रकारकज्ञानविषयः, घटत्वप्रकारकज्ञाततात्वात् तेनैव अन्यैव इति अनुमितिः। अयं घटः इति प्रत्यक्षं, तदा घटे ज्ञाततायाः उत्पत्तिः भवति। इयं ज्ञातता घटत्वविशेषकघटत्वप्रकारकज्ञानजन्या इति अनुमितिः तत्र वर्तते। घटत्वप्रकारकज्ञातता तेषां मतं ज्ञाततालिङ्गक अनुमितिमतं भवति भाट्टादिमतं।
इति नैयायिकानां मतमपि किं वर्तते परतः ग्रहः परतः इत्युक्ते परस्मात् अन्यस्मात् अनुमानादिकादित् यः ज्ञाने प्रामाण्यं ग्राह्यं भवति ततः एव भवति पूर्वम् उत्पन्नं घटप्रत्यक्षज्ञानं प्रमा सफलवृत्तिजनकत्वात् यत्र सफलवृत्तिजनकत्वं नास्ति तत्र प्रमत्वं नास्ति खलु यदा मरुमरीचिका स्वतोग्राह्यत्वस्य स्वरूपं यदि मीमांसकानां मतत्वेन सर्वेषामपि स्वतोग्राह्यत्वम् इत्येव निर्धारणं तत्र तत्र स्वरूपः मतत्रयेपि समानः वा इत्युक्ते न इत्येव वक्तव्यम् अस्माकं दृष्टमेव अस्ति गुरूणां मध्ये व्यवसायज्ञानं भवति मिश्राणां मध्ये व्यवसायज्ञानं भवति भाटानां मध्ये तु ज्ञातता लिमिता एवं खलु अस्माभिः दृष्टम् अत्र विवरेण पश्यामः मिश्राणां मध्ये इन्द्रियसन्निकर्षेण अयं घटः इति ज्ञानं भवति तदा अनुव्यवसायः ज्ञानविषयकं प्रत्यक्षं घटमहं जानामि इति अस्मिन् प्रत्यक्षे ज्ञानं ज्ञानविषयकप्रामाण्यं द्वयमपि विषयः यया सामग्र्या प्रामाण्यस्य आश्रयं ज्ञानं गृह्यते ज्ञानेन गृह्यते स एव सामग्र्या प्रामाण्यमिति गृह्यते अतः स्वतोग्राह्यत्वं तत्र स्वतोग्राह्यत्वम् इत्यस्य व्याख्या किमुक्तं स्वाश्रय विषयक ग्रह जनक सामग्री जन्म ग्रह विषय स्व इत्युक्ते प्रामाण्यं स्वाश्रयं भवति प्रामाण्यस्य आश्रयं ज्ञानमेव तत्र भेदः नास्ति स्वं प्रामाण्यं स्वाश्रयः अयं घटः घटत्ववद् विशेषक घटत्वप्रकारकः स्वाश्रय विषयक ग्रहः घटम् अहं जानामि इति व्यवसायः तादृश जनक सामग्री व्यवसायादिघटिका सामग्री मनः संयोगः आत्मा आत्मनस्संयोगः इत्यादि तज्जन्यः ग्रहः अनुव्यवसायः घटमहं जानामि तद्विषयत्वं घटत्ववद्विशेषक घटप्रकारक ज्ञानत्वरूपे प्रामाण्यम् अस्ति इति तेषां मतम् लाभाकराणां मते किम् उच्यते सन्निकर्षेण उत्पद्यमाने ज्ञाने अहं जानामि इत्यंशः सर्वेषु ज्ञानेषु अनुगतः एव अस्ति विषयभेदेन कामिति आकाङ्क्षायां तत्र तत्र अन्यः भवति स्वम् इत्युक्ते प्रामाण्यं स्वाश्रयः घटत्ववद्विशेषक घटत्वप्रकारकज्ञानत्वं स्वाश्रयः अत्र अयं घटः इत्याकारकः न घटमहं जानामि इत्याकारकज्ञानम् इति तेषां मतम् स्वभाषकत्वं स्वप्रकाशत्वं ज्ञानस्य स्वभावः अस्माभिः दृष्टमेव अतः स्वप्रकाशम् आत्मानमपि तत्र विषयीकरोति प्रामाण्यं स्वम् इत्युक्ते प्रामाण्यं मितिः माता नेयः इति तेषां मते त्रिपुटे कृत्य उच्यते खलु मितिः इत्युक्ते ज्ञानम् इति माता इत्युक्ते ज्ञानाशय आत्मा ज्ञानाशयम् आत्मा इति उक्तं खलु विषयः नेयः भवति सर्वेषु ज्ञानेषु मितिः माता वर्तते एव यदि निर्धारणं कर्तव्यं प्रामाण्यं ज्ञेयांशं स्वीकृत्य निर्धारणं कर्तव्यमस्ति इति वर्तते स्वम् इत्युक्ते घटत्ववद्विशेषक घटत्वप्रकारक ज्ञानत्वरूपप्रामाण्यं स्वाश्रयः इत्युक्ते घटमहं जानामि इति प्रत्यक्षस्य आकारः स्वाश्रय विषयक ग्रहः अपि एवमेव घटमहं जानामि इत्येव तज्जनक सामग्री इन्द्रियसन्निकर्षादिघटिका सामग्री तज्जन्यः ग्रहः घटमहं जानामि इति प्रत्यक्षं तज्ज्ञाने प्रामाण्यं वर्तते इति प्राभाकराणां मतम् व्यवसायः इत्युक्ते प्रत्यक्षः इत्युक्ते द्वयमपि तत्र सममेव भाट्टाः किं वदन्ति ज्ञानस्य प्रत्यक्षं भवति न भोः यतः अतीन्द्रियत्वात् यदा गुरुत्वं वर्तते अदृष्टं वर्तते तदेव ज्ञानमपि अतीन्द्रियत्वात् न प्रत्यक्षं तर्हि उत्पन्नं ज्ञानम् अस्माभिः कथं ज्ञायते इत्युक्ते ज्ञानस्वविषये पदार्थमेकं जनयति स एव पदार्थः ज्ञातता इति नाम्ना व्यवह्रियते अयं घटः इति ज्ञानं घटे ज्ञातताम् उत्पादयति
इयं ज्ञातता उत्पादविनाशशालिनी सविषयकापि भवति प्रत्यक्षयोग्यापि भवति यदाकारं ज्ञानं वर्तते तदाकारः ज्ञातता वर्तते ज्ञाने ये ये विषयाः वर्तन्ते सर्वेषामपि ज्ञाततायामपि विषयता वर्तते इयं ज्ञातता स्वजनकम् अनुमापयति ज्ञाने प्रामाण्यं ज्ञातताया अनुमीयते यस्मिन् ज्ञातता वर्तते स पदार्थः प्रमायां विषयः इति एकः अवगम्यते ज्ञाने प्रामाण्यस्य अनुमीयते प्रत्यक्षः हेतुः ज्ञातता घटः प्रमाविषयः ज्ञातता घटः इति स्वीकुर्मः पक्षे घटत्ववद्विशेषिकघटत्वप्रकारकज्ञानविषयः भवति साध्यं घटत्ववद्विशेषिकघटत्वप्रकारकज्ञाततावत्वात् इति भवति हेतुः स्वम् इत्युक्ते घटत्वद्विशेषघटत्वप्रकारकज्ञानत्वं स्वाश्रयः अयं घटः इति ज्ञानं स्वाश्रयविषयकग्रहः इयम् अनुमितिः घटः प्रमाविषयकः तज्जनकसामग्री ज्ञाततालिङ्गक परामर्श घटित सामग्री तज्जन्यः ग्रहः अनुमितिः इति तेषां मतं भाटानां मतं वर्तते मतत्रये साधारण्यं भवति अत्र स्वाश्रयविषयकग्रहजनकसामग्रीजन्यग्रहविषयत्वम् इति स्वतोग्राह्यत्वस्य लक्षणं मतत्रये अपि साधारण समानमेव अस्ति नैयायिकाः किं वदन्ति यदि स्वपक्षं स्थापयितुं नैयायिकानां कथं वक्तव्यमस्ति प्रामाण्यं येषां मतत्रयाणां स्वाश्रयविषयकग्रहजनकसामग्रीजन्यग्रहविषयत्वम् इत्येव उक्तं चेत् नैयायिकानां कथं वक्तव्यमस्ति स्वाश्रयविषयकग्रहजनकसामग्रीजन्यग्रहविषयत्वाभाववत् न स्वतो ग्राह्यत्वम् इत्येव खलु तेषां वक्तव्यं खण्डनं करणीयं खलु मीमांसकानां तदा अभाववत् विषयत्वाभाववत् इति वक्तव्यमस्ति नैयायिकानां मध्ये मीमांसकानां मते किं वर्तते नैयायिकानाम् अग्रे तेषां किं वर्तते स्वतोग्राह्यत्वमेव साधनीयम् अस्ति यदि स्वतोग्राह्यत्वस्य लक्षणम् एवम् उक्तं तेषां तदा वयं तेषां लक्षणे इतः पूर्वं केनापि सिद्ध साधिता न स्यात् तदेव खलु तेषां मतं भवेत् तदेव खलु वक्तव्यम् अन्यथा तत्र सिद्धसाधनदोषः वर्तते तेषां मतानुसारेण किं यदि स्वम् इत्युक्ते प्रामाण्यं स्वाश्रयः इत्युक्ते अयं घटः इति ज्ञानं स्वाश्रयविषयकग्रहः इति तेषाम् उक्तं खलु तदा नैयायिकेन पूर्वम् उक्तं खलु यैः उपायैः ज्ञानं गृह्यते सर्वैः प्रामाण्यं न गृह्यते किन्तु क्वचित् गृह्यते इति तेषां पूर्वोत्पन्नं ज्ञानं प्रमा सफलवृत्तिजनकत्वात् इति उक्तं तदपि पूर्वोत्पन्नं ज्ञानं प्रमा सफलवृत्तिजनकत्वात् तस्यामन्वितो ज्ञानं तद्गतप्रामाण्यमपि प्रामाण्यस्यापि विषयः वर्तते खलु अतः स्वाश्रयविषयकग्रहेण नैयायिकैः उक्तम् एतदपि स्वीकर्तुं शक्यते यदि नैयायिकेन पूर्वमेव उक्तं साधितं सिद्धम् अस्ति तदेव पुनः साधनीयं मीमांसकानां मध्ये सिद्धसाधनदोषः यदि नैयायिकः तेषां मतं खण्डनार्थम् एवं वक्तव्यं भवति चेत् तेन पूर्वं किम् उक्तं पूर्वोत्पन्नं ज्ञानं ब्रह्म सफलवृत्तिजनकत्वात् इति किम् उक्तं तत्तु खण्डितुं न शक्यते तत्तु तेषां स्वतोग्राह्यत्वलक्षणेन ग्राह्यते एव तदा तु नैयायिकानां मध्ये बाधः वर्तते अतः द्वयानाम् अपि एवं सिद्धसाधनदोषः बाधदोषः वर्तते इति कारणात् एतद् दोषद्वये वारणाय यावत्त्वम् इति विशेषणं सामग्र्यं तत्र दत्तं ज्ञानग्राहकत्वेन या सामग्री सर्वैः अङ्गीकृता सर्वविधसामग्र्या प्रामाण्यं गृह्यते स्वाश्रयविषयकग्रहजनक यावत् सामग्री जन्यग्रहविषयत्वम् इति मीमांसकानां यद्यपि मतत्रयं वर्तते स्वतन्त्रं वर्तते यदि वादविवादे मिश्राणां मतम् अग्रे पुरतः अस्ति नैयायिकः वादी भवति मिश्रमते
एकः भवति प्रतिवादी भवति इति वयं स्वीकुर्मः। स्वतो ग्राह्यत्वं स्वाश्रयविषयकग्रहः एव भवति खलु। स्वाश्रयविषयकग्रहः इत्युक्ते स्वाश्रयविषयकग्रहः कः भवति इत्युक्ते तिस्राणां मते कः भवति स्वाश्रयविषयकग्रहः अनुव्यवसायः तेषां मते उक्तं। नैयायिकानां मते वादीनां मते अनुमतिः तत्र तेषां मते तु अनुव्यवसायः न उक्तः। यदि मीमांसकानां मते स्वतो ग्राह्यत्वं स्वाश्रयविषयकग्रहः अनुव्यवसायः, नैयायिकानां मते सफलवृत्तिजनकत्वात् पूर्वम् उत्पन्नं ज्ञानं प्रमा इत्युक्ते अनुमतिः तत्र भवति स्वाश्रयविषयकग्रहः। यावती सामग्री तत्र कः भवति अनुव्यवसायः भवति मिश्राणां मते। यावती सामग्री इत्युक्ते अनुमतिः भवति नैयायिकानां। तदा यदा भेदद्वयं वर्तते, भेदः वर्तते खलु। भेदः वर्तते चेत् तत्र सिद्धसाधनदोषः यदि मीमांसकानां यावती सामग्री इत्युक्ते अनुव्यवसायः, तेन अनुव्यवसायः एव स्वाश्रयविषयकग्रहः इति स्वीकर्तुं शक्यते चेत् सिद्धसाधनदोषः वर्तते वा न वर्तते। नैयायिकानां तु अनुमितिरेव तत्र यावती सामग्री पदेन तत्र स्वीकृता भवति। तेषां मते तत् सामग्रीजन्यः ग्रहः, तत्तत् सामग्रीजन्यः ग्रहः अनुव्यवसायः साध्यते, तत्तु न सिद्धसाधनं भवति इति अस्माकम् इष्टं। तदेव नैयायिकेन सिद्धं किं भवति अनुमितिः। तत्र यावती सामग्री ज्ञानग्राहकाः इति वदामः चेत् नैयायिकानां मते यावती सामग्री ज्ञानग्राहकाः इत्युक्तं नास्ति, क्वचित् इत्येव तेषां मते इति बाधः न भवति। यावती सामग्री यावत्यः सामग्र्यः इत्युक्ते ज्ञानग्राहकाः न इत्यत्र तेषां मते बाधः न भवति। एवं द्वयोरपि मतस्य स्वयं द्वयोरपि तत्र नैयायिकानां मध्ये अपि मिश्राणां मध्ये अपि दोषस्य वारणं भवति। किन्तु एकः प्रश्नः वर्तते, यावन्तः सामग्री इत्युक्ते यावत् पदं सामग्र्यां निवेशितं भवति, सर्वाः सामग्री या सामग्री वर्तते सर्वाः सामग्री मिलित्वा एकं ग्रहम् उत्पादयितुं शक्यते तत्तु अप्रसिद्धः भवति चिन्ता इत्यावश्यकं कुर्मः चेत् तदा उच्यते। यद्यपि कण्ठतः सामग्र्यं यावत्त्वम् इति विशेषणं भवति, किन्तु यावत्त्वम् अत्र फलतः गृहे एव स्वीकरणीयं न तु सामग्र्यं। तदर्थः एवं भवति, स्वाश्रयविषयक ग्रहजन्याः ये ग्रहाः इत्येव भवति। ताः ग्रहाः एव ज्ञानग्राहकाः, ते एव ज्ञानग्राहकाः। धन्यवादाः, नमस्काराः। ये दोषाः सन्ति चेत् कृपया वारयन्तु इति, मम दोषपरिहारं कुर्वन्तु इति सर्वान् प्रार्थये। धन्यवादाः।